ओम श्री गणेशाय नमः। श्रीमन्नारायणीयं द्विषष्टितमं दशकं 62 इन्द्रयज्ञनिरोधनं तथा गोवर्धनयागम्। कदाचित् गोपालान् विहितमखसंभारविभवान् निरीक्ष्य त्वं शौरे मघवमदमुध्वंसितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छः को वायं जनक भवतामुद्यम इति। बभाषे नन्दस्त्वां सुतननुविधेयो मघवतः मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवीं नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीवा हि पशवः। इति श्रुत्वा वाचं पितुरयि भवानाह सरसं दिघे तन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिमिन्द्राय ददते। इदं तावत् सत्यं यदिह पशवो नः कुलधनं तदा जीव्यायासौ बलिरचलभर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टा ननु धरणिदेवाः क्षितितले ततस्तेऽप्याराध्या इति जगदिथ त्वं निजजनान्। भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्चन्तः बलिमददुरुच्चैः क्षितिभृते व्यधुः प्रादक्षिण्यं शुभृशमनमन्नादरयुताः त्वमादः शैलात्मा बलिमखिलमाभीरपुरतः। अवोचश्चैवं तान् किमिह वितथं मे निगदितं गिरीन्द्रोऽनन्वेष स्वबलिमुपभुङ्क्ते स्ववपुषा। अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्तानित्युक्ता जहृषुरखिला गोकुलजुषः। परिप्रीता याताः खलु भवदुपेता व्रजजुषः व्रजं यावत् तावत् निजमकविभङ्गं निशमयन् भवन्तं जानन्नप्यधिकरजसा क्रान्तहृदयः न सेहे देवेन्द्रः त्वदुपरचितात्मोन्नतिरपि। मनुष्यत्वं यातः मधुभिदपि देवेष्वविनयं विधत्ते चेन्नष्टः त्रिदश सदसां कोऽपि महिमा। ततश्च ध्वंसिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं स किल मघवा दुर्मदनिधिः। त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि प्रहिण्वन् बिभ्राणः कुलिशमयमभ्रे भगमनः प्रतस्थेऽन्यैरन्तः दहनमरुदाजैर्विहसितः भवन्मायानैव त्रिभुवनपते मोहयति कम्। सुरेन्द्रः क्रुद्धश्चेत् द्विजकरुणया शैलकृपयाप्यनातङ्गोऽस्माकं नियत इति विश्वास्य पशुपान्। अहो किन्नायातः गिरिभिदिति सञ्चिन्त्य निवसन् मरुद्गेहाधीश प्रणुदमुरवैरिन्मम गदान्।
सर्वत्र श्रीगोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।